ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलम्। अद्यतनीयः पाठः ऋक्सूक्तसङ्ग्रहस्य ऋग्वेदस्य द्वितीयमण्डलस्य द्वादशसूक्तं वर्तते। तत्र भगवतः इन्द्रस्य वैशिष्ट्यं भवति। इन्द्रस्य पराक्रमः कीदृशः वर्तते, कोऽयम् इन्द्रः किं कार्यं कृतवान्, तस्य किं बलं, कथं संसारे सर्वत्र इन्द्रस्य ऐश्वर्यस्य पूजा भवति, कथं देवानां राजा इति पदेन असौ इन्द्रः उच्यते। एतत् सर्वं अस्मिन् सूक्ते वर्तते। भगवान इंद्रः तो लोकानाम् उपकारकः, यतो हि वायुस्थानीयः अंतरिक्षस्थाने प्रमुखः देवः। प्रमुखः इत्युक्ते यथा मनुष्यस्य शरीरे दशेन्द्रियाणि भवन्ति, इन्द्रियाणां कार्यं वर्तते गात्रस्य संरक्षणं, परंतु किम एभिः दशभिः इन्द्रियैः गात्रं सुरक्षितं भवति, संरक्षितं भवति इति महान् प्रश्नः शतपथ ब्राह्मणे उत्थापितः। तत्र एका आख्यायिका वर्तते। आख्यायिका माध्यमेन एकैकम् इन्द्रियम् आगत्य वदति, मयि सर्वं बलं वर्तते। यदा चक्षुः आगतं, चक्षुः वदति अहं सर्वं करिष्ये, परन्तु किञ्चित् कालान्तरे चक्षुः अपि श्रमेण व्यथितम्। पुनश्च निद्रायां श्रमाधिक्यात् निद्रालीनं चक्षुः अभवत्। तस्मिन् काले प्राणः नास्ति शरीरे। ततश्च कर्णौ अत्र कर्णमध्ये सर्वाशक्तिः विद्यते नास्ति। अनेन प्रकारेण सर्वाणि इन्द्रियाणि आगत्य निवेदनं चक्रुः, परन्तु एतेषु एकम् अपि अहर्निशं यावत् कार्यं कर्तुं न शक्नोत्, न कृतवान्। ततः प्राणः वायुः, प्राणः उक्तवान् अहं सर्वं करिष्ये, अहर्निशं करिष्ये, न मे श्रमः भवति। ततश्च यदा मनुष्यः स्वपिति श्रमेण व्यथितो भवति, खिन्नो भवति, दुःखयुतो भवति, तदापि प्राणः चलति। गाढान्धकारे निद्रायां तन्द्रायां किंवा अचेतनावस्थायामपि तस्य प्राणः भवति। तस्मात् अयम् इन्द्रः प्राणस्थानीयः मध्यस्थानीयः वर्तते। तस्य इन्द्रस्य वैशिष्ट्यम् अस्मिन् तृतीये मंत्रे
मंत्रस्य स्वरूपमस्ति यो हत्वा हिमरिणा सप्त सिन्धून् योगा उदाजदपधा बलस्य यो अश्मनोरन्तरग्निं जजान संवृक् समस्सु सजनास इन्द्रः यः हत्वा अहिम अरिनाथ सप्त सिन्धून् यः गाः उत आजत अपाधा बलस्य यः अश्मनोः अन्तः अग्निं जजान संवृक् समत्सु सह जनास इन्द्रः। अरिनाथ आजत जजान सजनास इन्द्रः। अत्र बहूनि क्रियापदानि विद्यन्ते। जः अहिम हत्वा अरिनाथ सप्त सिन्धून्, अरिनाथ इति क्रियापदम्। यः कः भगवान् इन्द्रः, सूक्तस्य प्रमुखः देवः। इन्द्रः, यः इन्द्रः अहिम हत्वा, अहि इति किं लोके सर्पः, परन्तु अहि इति मेघः। कथमिच्यते? यदा निरुक्तस्य अध्ययनं भवति तत्र को वृत्रः मेघ इति नैरुक्ताः अपां च ज्योतिषश्च मिश्रीभावकर्मणः वर्षकर्मोपजायते तत्र उपमार्थेन युद्धवर्णा भवन्ति। अहिवत्तु खलु मन्त्रवर्णा ब्राह्मणवादाश्च बिभ्रद्भिः शरीरस्य स्रोतांसि निवारयाञ्चकार तस्मिन् हते प्रसञ्जिरे आपः अपां बिलमपि हितं यदासीत् वृत्रं जघन्वान् अपतद बवार। प्रथमे मंडले निरुक्ते तो ऋग्वेदे अपां बिलम अपि हितं यदासीत् वृत्रं जघन्वान् अपतद बवार। अयं भावः अहि मेघः भवति। अहिवत्तु खलु, अहि समः, अहिः मेघः। अरिनाथ हत्वा मेघस्य वधः भवति। इन्द्रेण एतत् कार्यं क्रियते। भगवान् इन्द्रः मेघस्य वधकर्ता वर्तते। मेघं हत्वा छित्त्वा विदारणं कृत्वा असौ इन्द्रः सप्त सिन्धून्, सप्त सागरान्, तो अरिनाथ रींग प्रश्रवणे धातुः सर्प सिन्धून् चन्दन अरिनाथ प्रैरायत प्रेरणं चकार स खलु प्रवहनाय यथा समुद्रस्य जलानि किंबा सप्त सिन्धून् सिन्धुः स्यन्दमानः नद्यः गंगादयः प्रमुखाः सप्त नद्यः याः नद्यः प्रस्रवन्ति भारते किंबा विश्वे ताः नद्यः अरिनाथ प्रवाहनाय प्रेरयत स एव इन्द्रः। सिन्धु इत्युक्ते स्यन्दमान प्रवाह युता नदी भवति। जतो जतो हि सर्पशिला सिन्धून् रीं प्रश्रवणे क्रियादि यश्च पुनः इन्द्रः यो गा उदाज
उत आजत योगाः उत आजत अपधा बलस्य बलस्य बलनामकस्य बलनामकः असुरः पुराणादौ प्रसिद्धः वर्तते बलः तादृशस्य बलस्य गाः अपधा गाः गौ इति पृथ्वी नामधेयं गौ इति पशु भवति मेघः भवति एकविंशति नामानि तत्र विद्यन्ते गाः उदाज उत आजत बलस्य यः खलु इन्द्रः बलस्य बलस्य तन्नामकस्य तन्नामधेयस्य निरोधात् अवरोधात् तस्य अवरोधः आसीत् असौ बलनामकः असुरः देवानां गाः चोरयित्वा मोहात् भ्रमात् प्रमादात् वा बलात् हठात् पराक्रमात् वा गिरिगह्वरे निरोधयामास गिरिगह्वरे तत्र तादृशस्य बलस्य हननं कृत्वा मारणं कृत्वा निरोधागाः उदाजत निरगमयत असौ खलु गुहातः धेनुः उदाजत निस्सारयत विद्रावयत इति भावः। अतः यो असमनोः अंतरग्निं जजान असमनोः यः असमनोः अस्मा इति पाषाणखण्डः सामान्येन तो पाषाणखण्डस्य संघर्षणेन अग्निः उत्पद्यते इति समर्थितः सिद्धान्तः लोकसिद्धश्च वर्तते पाषाणखण्डानां परस्परेण संघर्षणेन अग्निः उत्पद्यते संघर्षणेन अग्निः उत्पद्यते इति तु सिद्धः वर्तते परन्तु यत् अंत असमनः इत्युक्ते किम् अशनोति व्याप्नोति अंतरिक्षम् इति अस्मा मेघः मेघः अस्मा मेघः तो मेघः इत्युक्ते मेघस्य शरीरं केन निर्मीयते जलेन जलैः मेघस्य शरीरं निर्मीयते जलमेव तत्र भवति तो जलं प्रामुख्येन अग्निं शमयति अग्निः तापं शमयति स खलु तत्र अंतरिक्षमध्ये मेघे स इन्द्रः किं कृतवान् अग्निं जजान अग्निं वैद्युताग्निं अग्निः तत्रापि न मन्येत जलपृथिव्यामेव अग्निः भवति अंतरिक्षे दिवि द्युलोके इति निरुक्ते दैवत्काण्डे विस्तृतेन निर्मितम् इतः सर्वं चर्चितं वर्तते। अग्निं जजान जनि प्रादुर्भावे प्रकटयामास स खलु भगवान् इन्द्रः तत्रापि तस्मात् यो हि अग्निः अंतरिक्षमध्ये मेघे उत्पद्यते स अविन्धनः अग्निः भवति आपः इंधनानि यस्य अग्नेः अविन्धनम् इति
स असौ अग्निः तत्र जलमध्ये एव उत्पद्यते। कथं तावत् जलमध्ये भवति? अपां च ज्योतिषां च मिश्रीभावकर्मणा संघर्षणेन तत्र बृहती प्रक्रिया भवति वर्षणाय। वर्षकर्म सामान्येन कार्येन सामान्येन कर्मणा न संपद्यते अपितु बहूनि कर्माणि बहूनि कार्याणि तत्र क्रियन्ते देवैः। तस्मात् जः अश्मनः अन्तरग्निं जजान। कठिनम् अविश्वसनीयम् अद्भुतम् अलौकिकं कार्यम् एतत् यत् जलात् अग्नेः निस्सारणम्। तत्रापि ईंधनं तदेव वर्तते। तस्मात् यः इन्द्रः अस्य कार्यं सप्त सिन्धून् नदीनां प्रवहनं मेघं हत्वा मेघस्य विदारणं कृत्वा मेघमध्ये जलानि भवन्ति। यदि न पतति यदि भूमौ नागच्छति कथम अकालः दुर्भिक्षः भवति? दुर्भिक्षस्य कारणं किं? मेघात् जलबिन्दुः भूमौ न पतति। तस्मात् वक्तुं शक्यते यत् इन्द्रस्य यत् कार्यम् आसीत् तत् कार्यम् इन्द्रेण सम्यक्तया न सम्पादितम् इति वक्तुं शक्यते। परन्तु तत्र हेतुः मानवः। मानवस्य यद् दायित्वम् आसीत् यः धर्मः आसीत् यत् मानवेन मनुष्येन किं कर्तव्यं काले काले क्रियाविमुखः मनुष्यः यदा भवति आचारहीनः मनुष्यः यदा भवति तस्मिन् समाजे तस्मिन् देशे दुर्भिक्षः भवत्येव। तस्मात् संवृक् समस्तु सजनास इंद्रः यस्य समस्तु संभक्षयन्ति संवृक् वृक् संभक्षयन्ति योद्धॄन् यस्य कः इंद्रः किं करोति? संवृक् सम ब्रिज धातुः वर्तते संवृक् प्रत्ययेन। तो यस्य इंद्रः संवृक् समस्तु संभक् योद्धॄणाम् आयुंषि समदः संग्राम तेषु संवृक् भवति। वृणक्तेर्हिंसार्थस्य क्विपि रूपम् हिंसार्थः अस्य धातोः अर्थः हिंसा। संग्रामे किं भवति? तो संभक्षयन्ति समस्तु संग्रामे युद्धे योद्धॄणाम् आयुंषि जीवनानि भक्षयति। संग्रामः तेषु संवृक् भवति। स इंद्रः नाहमिति यः संवृक् युद्धेषु संहारकारकः देवः। शतगुं सेना अजयत् साकमिन्द्रः शतं सेना अजयत् साकमिन्द्रः। स खलु सर्वदा युद्धे रतो भवति। ततो हि अंतरिक्षे मेघेन सह वायुना सह मरुद्भिः सह सम्मेलनेन मेघस्य विदारणं मेघस्य वधः
सर्वदा प्रतिदिनं कर्तव्यं भवति इति नु वक्तुं शक्यते। यत् भारते यदा वृष्टिर्भवति तदा समग्रे विश्वे वृष्टिर्भवति, तथा न कालः, तत्र कालः पृथक् अस्ति, वृष्टेः कालः। तस्मात् अयम् इन्द्रः, भगवान् इन्द्रः सम्पूर्णे ब्रह्माण्डे अन्तरिक्षमध्ये स्थित्वा मेघानां विदारणम् अहर्निशं करोति। मेघेन तस्य युद्धं ऋग्वेदे प्रसृतं वर्तते। तत्र मेघस्य विदारणं प्रमुखं कर्म भवति। तस्मात् अयम् इन्द्रः एव स जना, हे जनाः, सः इन्द्रः अस्ति, नाहम् अस्मि। तस्मात् इन्द्राय आहुतिर्दीयते, नमः क्रियते। इंद्राय नमः। ओम विष्णवे नमः। ओम विष्णवे नमः। ओम विष्णवे नमः।